चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम् मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम् वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं भ्रातृभिः सह सीतया वन्दिताखिललोकाय रामभद्राय मङ्गलम् त्यक्तसाकेतवा अंत सीना फोटो दीना జగవగు జంబుల నెలకొన్న కప్పురపు నీర
कलिमलप्रध्वंसिनी कालिका काञ्चीपुरहारनामसुभगा काञ्चीपुरी नायिका कामाक्षी करिकुम्भसन्निभकुचा वन्दे महेशप्रिया काशाम्भांशुकभासुरा सदा ध्यायन्ति यां योगिनः मालां फालविलोचनां नवजपाव वन्दे महेशप्रिया वाग्देवीति च यां वदन्ति मुनयः क्षीराभिकन्येति च क्षोणीभृत्तनयेति च श्रुतिगिरो याम् आमनन्ति स्फुटम् एकानेकफलप्रदा बहुविधाकारास्तनूस्तवन्ति कामाक्षीं सकलार्ति भञ्जनपरा वन्दे महेशप्रिया मायावादिं कारणगमनां वन्दे महेशप्रिया कारुण्यकल्लोलिनी कामाक्षी शिवकामराजमहिषी वन्दे महेशप्रिया ह्रीङ्कारात्मकवर्णमात्रपठनात् ऐन्द्रीं श्रियं तन्वती चिन्मात्रा भुवनेश्वरी अनुदिनं भिक्षाप्रदानक्षमा विश्वाघौघनिवारिणी विमलिनीं स्वामी स्वामी अर्चने
కొడుకుని వచ్చేస్తున్నా సైడ్కి రాదే అయ్యో అంత లైన్ నుంచుని నందికి దండం పెట్టుమా. జరుగు జరుగు జరుగు. ఓం నమ శివాయ, ఓం నమ శివాయ, ఓం నమ శివాయ. పట్టుకోండి, పట్టుకోవచ్చండి. ఓం నమ శివాయ.